अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य नीत्यायोगेन आयोज्यमानस्य 11 शासि परिषदः उपवेशनस्य कुर्यात् अध्यक्षताम्। विकसित भारत एट 2047 इत्येतं संकल्पं समुद्दिश्य समावेशी मानव विकासे समाचर्येत तत्र विचारः। संयुक्त राज्य अमेरिका देशस्य सद्यस्तनेभ्यः आक्रमणेभ्यः परं ईरान देशेन विहिता होर्मुज़ इति मार्गस्य अवरोधाय घोषणा। संयुक्त राज्य अमेरिका देशेन सह किमपि प्रकारकं संवादं विधातुं विहितः प्रतिषेधः। अद्य रात्रिकालात् आरभते ऐषमः पादकन्दुक विश्वचषक प्रतियोगिता। सह नेतृत्वमतः मैक्सिको इति दलस्य दक्षिणाफ्रीका इति दलस्य च मध्ये क्रीडिष्यते प्रथमा स्पर्धा। अपि च ऑस्ट्रेलियन ओपन बैडमिंटन टूर्नामेंट इत्येतस्यां प्रतियोगितायाम् अद्य भारतीय क्रीडकानां मिथः स्यात् सामुख्यम्। स्पर्धायां पीवी सिन्धु ईशा रानी बरुआ इत्येतया समं कुर्यात् सामुख्यम्। तत्रैव तन्वी शर्मा मालविका बन्सोड इत्येतया समं खेलिष्यति। साम्प्रतं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य नवदिल्ल्यां नीत्यायोगस्य 11 शासि परिषदः समुपवेशनस्य अध्यक्षतां करिष्यति। एतत् समुपवेशनं विकसित भारत एट 2047 इत्येतदर्थं समावेशी मानव विकासः इत्येतस्मिन् विषये आधृतमस्ति। कार्यक्रमे तावत् राज्यानां केन्द्रशासितप्रदेशानां च मुख्यमन्त्रिणः, उपराज्यपालाः, केन्द्रीयमन्त्रिणः च प्रतिभागितां करिष्यन्ति। समुपवेशने आयुः, क्षेत्र, लिंग, सामाजिकार्थिक पृष्ठभूमिभ्यः परं प्रत्येकं नागरिकस्य कल्याणं, विकासं च केन्द्रीकृत्य रणनीतिषु चर्चा स्यात्। केन्द्रीय मन्त्रिमण्डलस्य उपवेशने एकः महत्वपूर्णः गतदिने प्रस्तावः पारितङ्गतः, यत्र प्रधानमन्त्रिणः नरेन्द्र मोदिनः ऐतिहासिकोपलब्धेः प्रशंसा कृतङ्गता। सुदीर्घकालं यावत् जनसेवायै निर्वाचितस्य प्रधानमन्त्रित्वेन कार्यभारसम्भालनार्थं मन्त्रिमण्डलस्य सहयोगिनः तदीयम् अभिनन्दनं कृतवन्तः। अत्रान्तरे मन्त्रिमण्डलस्य सदस्याः समुत्थाय प्रधानमन्त्रिणं प्रति सम्मानं समाचर्य तदीय नेतृत्वं प्रति आभारं प्रकटितवन्तः। तत्रैव भारतस्य इतिहासे निरन्तरं निर्वाचित प्रधानमन्त्रिरूपेण अधिकतमं दीर्घकालं यावत् देशसेवायै कीर्तिस्तम्भस्य विधानाय एनडीए इति संयुत्या दिल्ल्याः भारतमण्डपे प्रधानमन्त्री नरेन्द्र मोदिनः अभिनन्दनं विहितम्। समारोहे एनडीए संयुतेः शीर्षनेतारः उपस्थिताः अभवन्। अथ सर्वेपि प्रधानमन्त्रिणे वर्धापनानि शुभकामनाः च प्रकाशितवन्तः। अयं समारोहः देशं विकासस्य नवोन्नतिशिखरं नेतुं प्रधानमन्त्रिणः निर्णायकस्य सुदृढनेतृत्वस्य च सम्माने आयोजितं गतम्। विदेशमन्त्री डॉक्टर एस जयशंकरः स्वीये बुल्गारिया यात्रावधौ तत्रत्येन शीर्षनेतृत्वेन समं वार्तां कृतवान्। अत्रान्तरे व्यापार, निवेश, रक्षादिषु विषयेषु परस्परं सहयोगसंवर्धने चर्चा समाचरिता। अवधेयं यत् बुल्गारिया देशस्य यात्रामुद्दिश्य गतः डॉक्टर जयशंकरः बुल्गारिया देशस्य प्रधानमन्त्रिणं रुमेन रादेव इत्येतमपि सम्मिल्य देशयोः मध्ये अन्तरिक्ष, रक्षा, पर्यटन, उद्योग क्षेत्रेषु सहयोगसमेधनमुद्दिश्य विचारं कृतवान्। नवीन नवीकरणीयोर्जा मन्त्रालयस्य अन्तर्वर्तिना राष्ट्रिय सौरोर्जा संस्थानेन आयोजिते कार्यक्रमे केन्द्रीय मन्त्री प्रह्लाद जोशी इत्यसौ देशे फ्लोटिंग सोलर पीवी इत्येतस्य क्षमताकलनपरं प्रतिवेदनं प्रकाशितवान्। एतद्धि प्रतिवेदनं जलाशयेषु अथ ह्रदेषु
सौरोर्जा उत्पादनस्य संभावनानां वैज्ञानिकं विश्लेषणं प्रस्तौति। एतस्मिन् अवसरे केन्द्रीयमन्त्रिणा लघु जलविद्युत् परियोजनायाः अध्यन्तर्जालपटलस्यापि अनावरणं कृतवान्। एतेन साकमेव राष्ट्रियसौरोर्जासंस्थान रक्षा मन्त्रालययोः मिलिटरी इंजीनियरिंग सर्विसेस् इत्येतेषां मध्ये सहमतिज्ञापनपत्रे अपि हस्ताक्षरम् अभवत्। अनेन हि सहमतिपत्रेण रक्षाप्रतिष्ठानेषु सौरोर्जा परियोजनाभ्यः संवर्धनं मिलेत्। कार्यक्रमे ग्रीन एनर्जी एंड सस्टेनेबल डेवलपमेंट इत्याख्यस्य पुस्तकस्यापि विमोचनं जातम्। तावत् केन्द्रीयमन्त्री प्रह्लाद जोशी इत्यसौ कथितवान् यत् विकासम् अथ संसाधनं समाश्रित्य प्रशासनं कार्यं कुर्वत् अस्ति। We have released this floating solar potential and also small hydro scheme, whatever it was approved with the viability gap funding, and also book is released on the green energy, and also an MOU with the military engineering services, so that all the defense services, military services, buildings, everything can be solarized. तत्रैव विदेशराज्यमन्त्री कीर्तिवर्धनसिंहः मंगलवासरे इस्राएल देशस्य राष्ट्रियदिवससमारोहे सहभागितां कृतवान्। अत्रावसरे असौ इस्राएल देशस्य प्रशासनाय अथ तत्रत्येभ्यः नागरिकेभ्यः शुभकामनाः प्रदत्तवान्। कीर्तिवर्धनसिंहः कथितवान् यत् भारत इस्राएल देशयोः मिथः रणनीतिकसहभागितायाः सुदृढीकरणार्थं भारतं प्रतिबद्धमस्ति। असौ उभयोः देशयोः मध्ये शान्ति, नवाचार, समृद्धि सदृशानां विषयाणां विस्ताराय अपि बलं प्रदत्तवान्। साम्प्रतं विदेशवार्ता। पश्चिमैशिया देशे संयुक्तराज्य अमेरिका ईरान मध्ये संघर्षः पुनरपि चरमस्तरे अस्ति। संयुक्तराज्य अमेरिका देशस्य सेनया ईरान देशस्य अनेकेषु स्थात्रेषु आक्रमणक्रमः समारब्धः। संयुक्तराज्य अमेरिकायाः अधिकारिणाम् अनुसारम् एतानि आक्रमणानि ईरान देशेन अनारतं क्रियमाणस्य आक्रामककार्याचरणस्य प्रत्युत्तरे दुरापादितं गतानि। प्रत्युत्तरे तावत् ईरान देशस्य शीर्षसैन्याधिकारिभिः सञ्चेतितं यत् होर्मुज़ स्ट्रेट् इति मार्गतः गम्यमानानि पोतानि आलक्ष्य नूनं हि प्रहारः करिष्यते। अपरत्र संयुक्तराज्य अमेरिका देशस्य रक्षा सचिवः पीट हेग्सेथ इत्यसौ ईरान देशं सञ्चेतयन् उक्तवान् यत् संयुक्तराज्य अमेरिका देशः ईरान देशे कठोर कार्यान्वयनं करिष्यति अथ तदीयेषु मुख्यस्थानेषु विस्फोटकानि विस्फोटयिष्यति। तत्रैव राष्ट्रपतिना डोनाल्ड ट्रम्प इत्येतेन अपि उक्तं यत् यदि शान्तिसन्धिः न भवति तर्हि संयुक्तराज्य अमेरिका देशः पुनः ईरान देशे आक्रमणं करिष्यति। रक्षा सचिवः एतदपि उक्तवान् यत् यदि अस्माभिः विस्फोटैः एव संवादः कर्तव्यः चेत् वयं विधास्यामः। साम्प्रतम् अफगानिस्तान वार्ता। तत्र अफगानिस्तान देशे पाकिस्तानेन पुनरपि आक्रमणं कृतं येन तत्र 13 जनाः निधनं गताः, अनेके च व्रणिताः जाताः। तालिबान समूहस्य मुख्यः प्रवक्ता जबीहुल्लाह मुजाहिद इत्येषः कथितवान् यत् पाकिस्तानेन अफगानिस्तान देशस्य विमानमार्गस्य उल्लङ्घनं कृतमस्ति। इतः प्राक् ऐषमः मार्च मासे अपि पाकिस्तानेन अफगानिस्तान देशमालक्ष्य वायवीयम् आक्रमणं कृतमासीत्। तावत् एतादृशानि आक्रमणानि तालिबानेन मानवतायाः विरोधे अपराधत्वेन प्रतिपादितानि। बोलिविया देशस्य राष्ट्रपतिः आपत्कालस्य नियमनपरम् एकं विधेयकं हस्ताक्षरं कृत्वा तद्विधेयकं विधित्वेन प्रवर्तितवान्। एतं पदक्रमम् असौ तदा उत्थापितवान् यदा देशः दीर्घकालात् राजनीतिक-सामाजिक-सङ्कटं सम्मुखीकरोति अथ प्रदर्शनकारिणः राष्ट्रपतेः त्यागपत्रम् अभियाचन्ते। अवधेयं यत् एतद् विधेयकं प्रशासनाय आन्तरिकसङ्घर्षकाले, प्राकृतिकापदायाः समये अथ देशस्य सुरक्षाकाले विशेषपदक्रमम् उत्थापयितुम् अधिकारं प्रददाति। एतद् विधेयकं जून मासस्य 7 दिनाङ्के सदने पारितं गतम् आसीत्। विधिसन्दर्भे ध्यानास्पदमस्ति यत् एतद् आन्तरिक अशान्तिस्थितिसमये सेनायाः भूमिकां स्पष्टं करोति।
संयुक्तराज्यामेरिकादेशस्य संघीयन्यायाधीशः H1B इत्येतत् स्तरीये विदेशगमनानुमतिपत्रे डोनाल्ड ट्रम्प इत्येतेन प्रवर्तितम् अतिरिक्तम् $1,00,000 इति मुद्रापरं शुल्कं निरस्तीकृतवान्। अनतिचिरमेव निजनिर्णये न्यायाधीशः तत्र उक्तवान् निर्णयम् अवैधं प्रतिपादितवान् अथ उक्तवान् यत् डोनाल्ड ट्रम्प इत्येतेन विदेशगमनानुमतिपत्रे प्रवर्तितः अतिरिक्तशुल्कनिर्णयः सर्वथा विधिविरुद्धः अस्ति। क्रीडावार्तायाम् अद्य रात्रिकालात् आरभते ऐषमः पादकन्दुक विश्वचषकप्रतियोगिता। सह नेतृत्वमतः मेक्सिको इति दलस्य दक्षिणाफ्रीका इति दलस्य च मध्ये तत्र प्रथमा स्पर्धा क्रीडिष्यते। विश्वचषकप्रतियोगितायाम् एतस्मिन् संस्करणे 48 दलानि प्रतिभागितां करिष्यन्ति अथ आहत्य 74 स्पर्धाः खेलिष्यन्ते। प्रतियोगितायाः आयोजनं संयुक्तराज्य अमेरिका, कैनेडा, मेक्सिको इत्येते सम्मिल्य कुर्वन्ति। तत्रैव ऑस्ट्रेलियन ओपन बैडमिंटन टूर्नामेंट इत्येतस्यां प्रतियोगितायाम् अद्य भारतीयक्रीडकानां मिथः साम्मुख्यं स्यात्। एतस्यां स्पर्धायां PV सिन्धुः ईशा रानी बरुआ इत्येतया समं साम्मुख्यं कुर्यात्। तत्रैव तन्वी शर्मा, मालविका बंसोड इत्येतया समं खेलिष्यति। एतेन सहैव वार्तासंस्करणम् एतत् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।